ം പരമസുഖദം കേലം ജ്ഞാനമൂർത്തിഗനസദം തലക്ഷ്യം एकं नित्यं विमलमचलं सर्वधिसाक्षीभूतं भावातीतं त्रिगुणरहितं तं नमामि सद्गुरु लघुगोपालः काशीपुरे परमहंसेन उपयुक्तानि शय्यावस्त्रादीनि वस्तूनि आनीय अस्मिन् वराहनगरस्थमठे स्थापितवान् काशीपुरे पाकं कुर्वतः ब्राह्मणानेव अत्रत्य पाकार्थं योजितवन्तः ज्येष्ठगोपालः एव अस्य मठस्य प्रथमः स्थायि निवासी शरच्चन्द्रः केवलं रात्रिम् अत्र यापयति स्म आदौ आदौ स्वस्य स्वस्य अनुकूलतानुगुणं शरच्चन्द्रः शशिः बाबुरामः निरञ्जनः कालीप्रसादः च एते तदा तदा मठम् आगत्य गच्छन्ति स्म परमहंसस्य महासमाध्यनन्तरं तारकः बृन्दावनं गत्वा तत्र कतिपयमासान् यापयित्वा पुनः कल्कत्तां प्रत्यागमनानन्तरम् अस्मिन् मठे एव स्थायिरूपेण भवितुम् आरब्धवान् अस्य मठस्य स्थापनं यदा अभवत् तदा राखालः योगीन्द्रः लाटुः कालीप्रसादः च

एतं मठम् आगत्य जपतपादिभिः कतिपयघण्टाः यापयित्वा प्रतिगच्छन्ति स्म किञ्चित् कालानन्तरं नरेन्द्रः राखालः निरञ्जनः शरच्चन्द्रः शशिः बाबुः रामः योगीन्द्रः लाटुः च सहसा संसारं त्यक्त्वा मठम् आगतवन्तः इतोपि किञ्चित् कालानन्तरं शारदाप्रसन्नसुबोधौ मठम् आगत्य सम्मिलितवन्तौ नरेन्द्रस्य प्रियः गदाधरः नियतं मठम् आयाति स्म एषः एव काशीदेवालये सायङ्कालीनमङ्गलारात्रिकस्तोत्रं शिष्टान् सोदरान् पाठितवान् एषः तपश्चरणार्थं तिब्बेतं गत्वा तत्र उषित्वा ततः प्रत्यागमनानन्तरं मठम् आगत्य सम्मिलितवान् हरिः तुलसीः च तदा तदा मठम् आगच्छन्तौ सन्तौ अन्ते तौ अपि मठं सम्मिलितवन्तौ सुरेन्द्रः धन्यपुरुषः एतस्य कारणादेव परमहंसस्य युवकशिष्याः स्वगृहादीनि त्यक्त्वा भगवत् साक्षात्कारार्थम् एकत्र वस्तुं शक्तवन्तः कामकाञ्चनत्यागः एव भगवत्साक्षात्काराय उपायः इति परमहंसस्य प्रधानः उपदेशः एतम् उपदेशम् अनुष्ठातुम् एते युवकाः कामकाञ्चनत्यागं कृत्वा आगतवन्तः आसन् एतेभ्यः युवकेभ्यः सर्वाः अनुकूलताः सुरेन्द्रेण कल्पिताः परमहंसस्य शिष्याः मठे अनाथबालाः इव वसन्तः कदाचित् गृहभाटकं दातुम् अपि धनं न भवति स्म कदाचित् भाण्डागारः रिक्तः भवति स्म केवलं सुरेन्द्रः तदा तदा आगत्य एतेषां व्यवस्थां कृत्वा गच्छति स्म सः एतेषां सन्न्यासिनां अग्रजवत् आसीत् पश्चात् एतस्य अकृत्रिमप्रीतिं स्मृत्वा अस्य मठस्य सन्यासिनः उपकारस्मरणाश्रूणि श्रावयन्ति स्म एतं मठं भक्ताः वराहनगरस्य मठः इति व्यपदेष्टुम् आरब्धवन्तः नरेन्द्रः राखलः शिष्टाः युवकशिष्याः च तीव्रवैराग्ययुताः सन्ति कदाचित् राखालस्य पिता तत्र आगत्य राखालं, गृहं प्रत्यागन्तुम् अयाचत राखालः अवदत् भवान् वृथा किमर्थम् एतावता श्रमेण अत्र आगतवान् अहम् अत्र अतीव आनन्देन अस्मि भवान् मां विस्मरति इव अहं भवन्तं विस्मरामि इव आवाभ्यां द्वाभ्यामपि शक्तिं देहि इति भवान् भगवन्तं प्रार्थयतु इति एते युवकशिष्याः स्वगतं वदन्तस्सन्ति वयं कदापि संसारजीवने पदार्पणं न कुर्मः कामकाञ्चनत्यागिभिः भवितव्यम् इति परमहंसः उपदिष्टवान् उपदिष्टवानस्ति अतः अस्माभिः अस्माकं गृहं गत्वा भवितुं कथम शक्यते इति